सुप्रभातं सर्वेभ्यो नमस्कारः। नमः सभाये सभापतिभ्यश्च। मम नाम तेजसः। अहं तृतीयकक्षायाः पठन् अस्मि। सर्वेभ्यो अपि गणतन्त्रदिवसस्य शुभाशयाः। अधुना अहं गणतन्त्रदिनस्य विषये यथामति वक्तुम् इच्छामि। स्वतन्त्रभारतदेशे जनवरी मासस्य 26तमे दिनाङ्के भारतस्य गणतन्त्रः अभवत्। गणतन्त्र इत्युक्ते भारतसंविधानस्य अङ्गीकारः इति। अस्मिन् भारते विविधमतानां जनाः निवसन्ति। सर्वेषां कृतेपि एकमेव संविधाने वर्तते। अस्माकं देशस्य ध्वजः त्रिवर्णध्वजः। केशरवर्णत्यागस्य श्वेतवर्णः शुचितायाः एवं हरितवर्ण समृद्धे प्रतीकः वर्तते। त्रिवर्णध्वजः राष्ट्रगौरवस्य च प्रतीकः। अस्माकं देशस्य सर्वेषां जनानां कृते नीतिनियमाः संविधानाय समानरीत्या एव भवति। भारतस्य छात्राः वयं संविधानाय सर्वदा गौरवं प्रदाय भारतस्य प्रगतिं कुर्मः। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः।